नमस्ते स्नेहितर। ॐ श्रीराघवेत्राय नमः ॐ मन्त्रालयनिवासिने नमः ॐ श्रीराममानसाय नमः देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी नमः देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी नमः श्रीराममानसाय नमः ॐ देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी नमः ॐ श्रीरा श्रीराममानसाय नमः ॐ देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी य नमः ॐ देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी नमः श्रीराममानसाय नमः ॐ देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी नमः ॐ श्रीराग् श्रीराममानसाय नमः ॐ देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी ॐ मन्त्रालयनिवासिने नमः ॐ श्रीराममानसाय नमः ॐ देवकीनन्दनाय नमः वस्वामी ॐ देवकीनन्दनाय नमः ॐ हयग्रीवस्वामी नमः ॐ श्रीराममानसाय नमः ॐ देवकीनन्दनायन ಇದರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಅಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು